शुभस्य पूर्वाचरितैः कृतं शुभैः शरीरभाजां भवदीयदर्शनं व्यनक्ति कालत्रतयेऽपि योग्यताम्। अत्र समागतान् जगद्गुरून् श्री स्वयं प्रकाश सच्चिदानंद सरस्वती स्वामिपादान् प्रणिपत्य एवं अनुपदम् उक्तं महाकवेः पद्यं स्मृत्वा अत्र आळ्वार्पेट् नगरे विद्यमान आस्तिकसमाज पक्षतः एतेषां श्रीचरणानां स्वागतीकर्तुम् अहं नियुक्तः। अत्र विराजमानाः श्रीचरणाः विद्यातपोमूर्तयः अस्मान् विशिष्य एतन्नगरस्थान् अनुग्रहीतुम् अत्र समागताः वर्तन्ते। इदं स्थलं तेषां तपसा पवित्रीकृत्य सर्वेषां निरवग्रह आशिषः प्रदातुं समागताः सन्ति। अस्माकं भागधेयमेतत्। विशिष्य इदं मण्डपं शताधिकसंवत्सरेभ्यः प्राक् आस्तिकवर्येण रत्नमय्यर् इति प्रातस्मरणीयेन आरब्धं निर्मितम् इदं मण्डपं बहून् आस्तिककार्यविशेषान् निर्वर्तयितुं नाम धार्मिककार्यविशेषान् निर्वर्तयितुम् इदं मण्डपं निर्मितम्। अत्र अनेके उपन्यासाः बहुभिः महद्भिः कृताः वर्तन्ते। शेङ्कालिपुरम् अस्मत्कुलकूटस्थैः ब्रह्मश्री सोमवीथिभिः अनन्तरामदीक्षितेन्द्रैः एवं अनेकैः महद्भिः अत्र उपन्यासः कृतः। एवं काञ्ची जगद्गुरवः प्रातस्मरणीयाः श्री श्री चन्द्रशेखरेन्द्र सरस्वती स्वामिपादाः अत्र समागत्य स्वीय चातुर्मास्य व्रतम् अन्वतिष्ठन् अत्रैव पूजामण्डपे चन्द्रमौळीश्वर महात्रिपुरसुन्दरी समेत चन्द्रमौळीश्वर पूजां कृतवन्तः। एवं श्री जगेन्द्र सरस्वती स्वामिपादाः एवं तदन्तेवासिवर्याः अपि स्वामिपादाः अत्र समागताः। एवमेव दक्षिणाम्नाय शृङ्गगिरि श्री शारदापीठाधिपाः जगद्गुरवः श्री श्री भारतीतीर्थमहास्वामिनः स्वीयचरणस्पर्शनेन इदं स्थलं पवित्रीकृतवन्तः। एवमेव अनेके श्रीचरणाः अत्र समागताः सन्ति। तस्मिन् पथि इदानीं शारदा स्वरूपाः एते महान्तः श्रीचरणाः अत्र समागताः। इतोपि अस्मिन् स्थले वेदपारायणानि एवं सङ्गीतसेवादिकम् इत्यादिकम् अनेकं कार्यं प्रवर्तमानम् अस्ति। अत्र विशिष्य एकमासं यावत् सम्पूर्णघनपारायणं महता वैभवेन निर्वर्तितं। कृष्णयजुर्वेदतैत्तिरीयशाखायाः सम्पूर्णघनपारायणं 20 घनपाठिभिः महता वैभवेन निर्वर्तितम्। एवं इतोपि भविष्यति एतेषाम् अनुग्रहेण। अतः पुनः समाजपक्षतः स्वागतं स्वागतम् इत्युक्त्वा मम वाणीम् अत्र अहम् उपसंहरामि। क्षमां प्रार्थये। नमस्कारः। तुम विस्मृतः नाम अत्र अस्माकं ज्येष्ठाः निर्वाहकाः श्रीमान्
अनेकश्रीमन्तः श्रीसीताराममहोदयाः अत्र सन्ति। अतीव वृद्धाः, 90 वयः सञ्जातं तेषां। ते तु एतेषां अस्य समाजस्य मुख्यनिर्वाहकाः। एवं तेषामपि अनुग्रहः कर्तव्यः इति अहं सम्प्रार्थ्य विरमामि। सिद्धि विनायक मूर्ति की जय। गोपिका जीवन स्मरणं गोविंद गोविंद। जानकी कांत स्मरणं जय जय राम राम। नमः पार्वती पतये हर हर महादेव। आंजनेय स्वामी की जय। परम पूज्य श्रीमद् जगद्गुरु शंकराचार्य श्री श्री स्वयं प्रकाश सच्चिदानंद सरस्वती महास्वामी जी की जय। ఇక్కడ இப்படி வந்து அந்த பக்கமாக வந்து அப்படியே வரட்டாங்க. எப்படி ஒரு வருஷம் பண்ணுறோம்.